अहं सोनाली वाजपेयी अद्य संस्कृतवाङ्मये कविशिक्षाविषयस्य संक्षिप्तं विवेचनं प्रस्तुतं प्रवृत्तास्मि। अयं विषयः मम PhD शोधकार्यस्य प्रमुखविषयः अस्ति। काव्यशास्त्रे काव्यस्य अनेकानि तत्त्वानि प्रसिद्धानि सन्ति, तथापि कविशिक्षा इति संकल्पना प्राचीनत्वे अपि संस्कृतवाङ्मये प्रायः नवीनपदत्वेन एव परिलक्ष्यते। काव्यस्य सैद्धान्तिक तथा व्यवहारिक स्वरूपं सम्यक् व्याख्यातुं परवर्तिषु कालेषु अनेकैः विद्वद्भिः स्वविद्यायाः प्रगल्भः परिचयः प्रदर्शितः। अयं विचारप्रवाहः आचार्यभरतात् आरभ्य अद्यतनकालपर्यन्तं सततम् अविच्छिन्नरूपेण प्रवहति। यत्र सैद्धान्तिकपक्षस्य निरूपणं काव्यशास्त्रे आचार्यैः भामह, दण्डी, वामन, रुद्रट, मम्मट, विश्वनाथ आदिभिः सम्यक् कृतं, तत्रैव व्यवहारिकपक्षस्य दायित्वं कविशिक्षासम्बद्ध आचार्येषु न्यस्तमभूत्। तत्र प्रमुखतया आचार्याः क्षेमेन्द्र, राजशेखर, अमरचन्द्र अरिसिंह, देवेश्वर, विनयचन्द्र सूरिश्च इत्यादयः उल्लेखनीयाः सन्ति। सर्वप्रथमं वयं कविशिक्षाशब्दस्य व्युत्पत्तिम् अवलोकयिष्यामः। कविशिक्षा इति पदं लौकिकशब्दः वर्तते। अयं शब्दः कवि तथा शिक्षा इत्येतयोः पदयोः संयोगेन निर्मीयते। कविवर्णने इति शब्दात् इन शब्दप्रत्ययः विधीयते, तथा शिक्ष धातोः स्त्रीविवक्षायां टाप प्रत्ययः विधीयते, येन शिक्षा इति शब्दः निष्पद्यते। तत्पश्चात् प्रश्नः उद्भवति, एषा का कविशिक्षा? कविशिक्षा नाम कवीनां प्रशिक्षणस्य सा प्रक्रिया भवति या तेषां सृजनात्मकं शक्तिं विकसितुं, भाषाशुद्धिं साधयितुं तथा काव्यनिर्माणस्य तत्त्वज्ञानं बोधयितुं सहायं करोति। यथा आचार्य क्षेमेन्द्र उद्घोषयति, शिष्याणाम् उपदेशाय विशेषाय विपश्यताम् अयं सरस्वती सारः क्षेमेन्द्रेण प्रदर्श्यते। कविः केवलं शब्दानां संयोजकं न भवति, किन्तु काव्यजगतस्य स्रष्टा भवति। अत एव सः प्रजापति संज्ञा अलङ्कृतः। अयम् उक्तिः अस्ति, अपारे काव्यसंसारे कविरेकः प्रजापति, यथास्मै रोचते विश्वं तथेदं परिवर्तते। कवित्वस्य विकासेः त्रयः प्रमुखाः हेतवः सन्ति। यथा चन्द्रालोके उक्तिः अस्ति, प्रतिभैव श्रुताभ्याससहिता कवितां प्रति हेतुर्मृदम्बुसम्बद्धा बीजमाला लतामिव। अतः सर्वप्रथम त्रयः प्रमुखाः हेतवः सन्ति। प्रथमं प्रतिभा, द्वितीयः अभ्यासः, तृतीयः व्युत्पत्तिः च अस्ति। प्रायः संस्कृतवाङ्मये समस्तैः काव्यशास्त्र आचार्यैः अभ्यासतत्त्वस्य विवेचनं विविधरूपेण कृतमस्ति। केचन आचार्याः तस्य निरूपणं स्वतन्त्रतत्त्वतया कुर्वन्ति, अपरैः तु प्रतिभायाः व्युत्पत्तेः च सहायकतया तस्य महत्त्वं प्रतिपादितम्। केषाञ्चन आचार्याणां मते अभ्यास एव काव्यनिर्माणस्य प्रमुखः अपि तु एकमात्रः हेतुर्भवितुमर्हति। गुरुसमीपे निवसन् अथवा कवीनां कृतिभ्यः निरन्तरं शिक्षाग्रहणं स्वयमेव विविधकाव्यविधीनां रचनायाः प्रवृत्तिः या क्रियते सा एव अभ्यासः इति कथ्यते। कविः स्वभावतः संवेदनशीलः प्रतिक्रियाशीलश्च भवति। अतः कविशिक्षा सम्बद्धः न केवलं कवेः बाह्यपरिवेशेन सह भवति, अपि तु तस्य आन्तरिकशिक्षकेन अपि भवति। अभ्यासद्वारा लब्धा शिक्षा अपि वस्तुतः कविशिक्षायाः एव एकं स्वरूपम् अस्ति। अभ्यासेन एव कविः शब्दार्थयोः यथोचितप्रयोगं, रसस्य अलौकिकमाधुर्यम्, अलङ्काराणां वैचित्र्यं तथा भाषायाः शिष्टसौन्दर्यं सम्यक् अवगत्य उत्तमानि काव्यानि निर्माति। कविशिक्षा इति पदस्य द्वौ प्रमुखौ अर्थौ प्राप्यते। उभयोः आधारः अभ्यास एव मन्यते। प्रथमव्युत्पत्तौ कविभ्यः शिक्षा इति रूपं दृश्यते, द्वितीयव्युत्पत्तौ कवीनां शिक्षा इति अर्थः गम्यते। कविशिक्षायाः युक्ता परिभाषा तत्रैव सम्भवति यत्र कविकेन्द्रस्थं कृत्वा अभिधालक्षणां
व्यञ्जनादिवृत्तीनां माध्यमेन गुणदोषादीनां विवेचनं क्रियते। प्राचीनकाले भारतमुनि विरचिते नाट्यशास्त्रग्रन्थे आरभ्य आधुनिककालपर्यन्तं प्रायः सर्वेषां काव्यशास्त्र आचार्याणां ग्रन्थेषु अलङ्कार गुणदोषादीनामेव निरूपणं प्राधान्येन दृश्यते। भारतस्य परवर्तिषु काव्यशास्त्र आचार्येषु प्रथमतः स्थानं भामह इत्यस्य भवति। तेन विरचिते काव्यालङ्कारग्रन्थे काव्यहेतूनां निरूपणप्रसङ्गे काव्यशिक्षायाः स्पष्टः उल्लेखः कृतः। तदनन्तर वाग्भट नामक आचार्य कविशिक्षायाः विस्तृतां व्याख्या प्रस्तौति। तथापि तस्य विवेचनम् अभ्यास तत्त्वस्य अन्तर्गतम् एव दृश्यते। गुरोः समीपे निवसन काव्यरचनात् सम्बन्धं यत् विशेषज्ञानं लभ्यते सः एव अभ्यास इति निर्दिष्टः। अस्यैव प्रसङ्गे आचार्येण शिक्षाग्रहणस्य बहवः उपायाः अपि सङ्गृहीताः। वाग्भटानन्तर काव्यशिक्षाया प्रमुख आचार्यौ अमरचन्द्र तथा अरिसिंह इत्येतौ उच्यते। ताभ्यां कविशिक्षाया निश्चित परिभाषा न प्रदत्ता, किन्तु कविशिक्षाया क्रमबद्ध अध्ययनस्य विस्तृतं विवेचनं प्रस्तुतम्। ततः परमदेवेश्वर इत्यस्य उल्लेखः प्राप्यते। आचार्येण स्वग्रन्थे कविकल्पलता इत्यत्र उक्त यत् अनेकेषां कविशिक्षाग्रन्थानाम् अवलोकनं कृत्वा तथा कविश्रेष्ठानां कृतिषु अवगाह्य शीघ्रश्लोकसिद्धये अयं ग्रन्थः मया विरचितः। अनेनैव कविशिक्षायाः विस्तृतं स्वरूपं निरूपितम्। तदनन्तर केशवमिश्र कृतः अलङ्कारशेखर नाम ग्रन्थः विवेचनीयः। अस्मिन् ग्रन्थे विविधकाव्यशास्त्रीयमतानां समन्वयात्मकं प्रवृत्तिः दृश्यते। काव्यस्वरूपनिरूपणप्रसङ्गे एव काव्यशिक्षायाः परिभाषा प्रदत्ता। शब्दार्थौ सगुणौ काव्यं तन्मुदेयशसेऽथवा तच्च शुद्धोपदेशभ्यः शिक्षाणां वशतो भवेत्। कवीनां समाजः स्वभावतः स्वतन्त्रः भवति। अतएव निरङ्कुशाः कवयः इति प्रसिद्धोक्तिः प्रचलिता। तथापि कविभिः मुख्यतया द्वौ पक्षौ निरूपितौ, भावपक्षः तथा कलापक्षः। एतयोः उभयोः आधारः वर्णविषय एव मन्यते। अस्य वर्णविषयस्य अनुरोधेन कविभिः या परम्परा निर्मिता सा एव कविशिक्षा इति कथ्यते। विनयचन्द्र नाम आचार्यः शिक्षायाः अनेकान् भेदान् प्रयोजनानि च प्रतिपादयति। कविमानसस्य अभ्यासे प्रेरणा सम्भवति, किन्तु तदा एव यदा तस्य प्रयोगस्य व्यापकनियमाः तथा आधाराः सुस्पष्टतया उपलब्धाः स्युः। कविमनसि एतेषां प्रायोगिकनियमानां चेतना एव कविशिक्षायाः सूचिका भवति। कविशिक्षा परम्परायां बहूनि तत्त्वानि समाविष्टानि सन्ति, यथा कविसमयः, उपमाननियोजनं, व्याकरणनियमाः, छन्दप्रयोगाः, देशकालविवेचनम् इत्यादयः। कविसमयस्य विस्तृतं निरूपणं राजशेखर विरचितानां काव्यमीमांसा नाम्नि ग्रन्थे प्राप्यते। अशास्त्रीयम् अलौकिकं परम्परायातं यमर्थम् उपनिबध्नन्ति कवयः कविसमये। राजशेखरस्य मते प्राचीनाः विद्वांसाः वेदशास्त्रादीनि सम्यक् अधीत्य देशान्तराणि भ्रमित्वा यान् अर्थान् अनुभूतवन्तः तान् एव स्वकाव्येषु निरूपितवन्तः। अनन्तरकालीनैः कविभिः तेषाम् एव शब्दार्थानां परम्परया प्रयोगः कृतः, यः शनैः शनैः कविसमय इति नाम्ना प्रसिद्धिं प्राप्तवान्। अतः कविसमयः सः शब्दार्थपरम्परारूपः प्रयोगः, यः काव्ये प्रचलितः सन् शास्त्रीयम् अलौकिकव्यवहारात् किञ्चित् भिन्नः भवति, सः कथयति ननु एष दोषः।
पूर्वे हि विद्वांसः सहस्रशाखं साङ्गं च वेदम् अवगाह्य शास्त्राणि च अवबुध्य देशान्तराणि द्वीपान्तराणि च परिभ्रम्य यान् अर्थान् उपलभ्य प्रणीतवन्तः तेषां देशकालान्तरवशेन अन्यथा तु अपि तथात्वेन उपनिबन्धो यः स कविसमयः। कविसमय शब्दश्चायं मूल पश्यद्भिः प्रयोगमात्रदर्शिभिः प्रयुक्तो रूढञ्च। तत्र मम्मट विरचिते काव्यप्रकाश ग्रन्थे दोष विवेचन प्रसंगे प्रसिद्धि विरुद्धता इति दोषस्य अंतर्गतं कविसमयस्य उल्लेखः कृतः। कविसमयस्य अथवा कविप्रसिद्धेः उल्लङ्घने प्रसिद्धिविरुद्धता दोषः भवति। मंजीरादेशरणितप्रायः पक्षिचकूदितप्रभृति स्तडितवणितादिस्तुरते मेघादिषु गर्जितप्रमुखम् इति प्रसिद्धिम् अतिक्रान्तम्। एवमेव विश्वनाथकृते साहित्यदर्पण ग्रन्थे अपि अप्रयुक्तत्वदोषः निरूपितः, यस्मिन् पदस्य कोशादिषु प्रसिद्धिः सति अपि कविसम्प्रदाये तस्य प्रयोगो न दृश्यते। अतएव अप्रयुक्तत्वदोषात् स एव कविः रक्षितुं शक्नोति यः काव्यसाहित्यस्य सम्यक् अध्ययनं तथा अनुशीलनं कृतवान्। एवं कविशिक्षायाः परम्परायां कविसमयः प्रसिद्धिपरम्परा व्याकरणनियमः छन्दप्रयोगः उपमाननियोजनम् इत्यादयः तत्त्वानि महत्वपूर्णस्थानानि वहन्ति। तथैव दोषविवेचने दोषस्य अपि उल्लेखः प्राप्यते। प्रसिद्धित्यागः घोरो वारि मुचाम्रवः। अयं प्रसिद्धित्यागनामकः दोषः उच्यते। यथा कविसमये प्रतिष्ठितायाः प्रसिद्धेः परित्यागः क्रियते तदा स दोषः प्रसिद्धित्यागः इति कथ्यते। उदाहरणरूपेण एकः श्लोकः वर्तते घोरो वारि मुचाम्रवे इति वाक्ये मेघानां गर्जनवर्णने रवः इति शब्दस्य प्रयोगः कृतः, परन्तु अयं प्रयोगः कविसम्प्रदायं न स्वीकृतवन्तः। कविपरम्परायां तु मेघानां गर्जनस्य निर्देशार्थः गर्जितम् इति शब्दस्य प्रयोगः एव समुचितः तथा प्रचलितः मन्यते। अतएव अत्र कविसमय प्रसिद्धेः त्यागात् प्रसिद्धित्यागदोषः दृश्यते। कवीनां समय ख्याते गुणः ख्यात विरुद्धता। अत्र ख्यात विरुद्धताम् उदाहरणमस्ति मालिन्यं व्योम्नि पापे यशसि धवलता वर्ण्यते हासकीर्त्यौ रक्तौ च क्रोधरागौ सरिदुदधि गतं पंकजेन्दि वरादि तोयाधारे खिलेपि प्रसरति च मरालादिकः पक्षिसङ्को ज्योत्स्नापेया च कोरयो जलधर समये मानसं यान्ति हंसा। अतः कविशिक्षा केवलं काव्यरचनायाः तकनीकी प्रक्रिया न भवति, अपितु सा कवेः अन्तःकरणस्य संस्कारप्रक्रिया अपि भवति, या तस्य सृजनात्मकतां विकसत्य साहित्यपरम्परायाः समृद्धौ महत्वपूर्ण योगदानं ददाति। धन्यवादः।